विश्वाचन्द्रस्तवसूर्यः अहानिशं भवन्तुरश्च कुम्भ्रात्रिप्रतिदीयता शकुशानो युच्छदुषमादित्यः पुदेतुनः शिवानश्चन्द्रमा भवत्समृढीका सरस्वती मातेभ्यो सदृशी इहायै वास्पति वनान्ता सामेशान्ता विदक्षवेद अन्तरिक्षशान्तिराशान्तिरोषदेशान्ति ब्रह्मशान्ति ब्राह्मणशान्ति शान्तिरेव शान्ति शान्तिर्मेऽस्तु शान्तिः तया हरुषात्या सर्वशात्या वक्ष्यन्त्युपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मेऽस्तु शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशां गुणं पुरुष एवेदगुं सर्वं यद्भूतं यश्च भव्यो वृथाकृतस्तस्येषाः यदन्नेनाधिरोहति एतावानश्च महिमातृजयश्च ये तस्मात् दीर्घार्थकृतः संवृतं वृषभाद्य पशुविस्तारिश्चक्रे वायुव्यात् आरण्यान् ग्राम्याश्च ये तस्मात् दीर्घार्थकृतः चक्रं प्रविद्वान् प्रतिरक्षतः तदेवं विद्वाननुतैः भवति नान्यक्पन्थायनाय विद्यते यज्ञेन तस्य देवा अतन्वशे ह्रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रि पार्श्वे नक्षत्राणि रूपो अश्विनौ व्याप्तो नरायाश्च बाह्या अलक्ष्मीः उपयितुमां देवसखकीर्तिश्च मनिना सह ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं धातवेधो ममावह त्वां ममावह जातवेधो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् यासां देवादिवि कृण्वन्ति वक्षं या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोऽन्धन्ति शुक्रास्तान आपश्यन्त्वस्यो नाभवन्तु शिवे नमः दिक्षुषा विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ सुजये नमः ॐ स्वाहायै